कुमारानीनामदेवत्याः सायचन्द्रिकानामदेवस्य कुमारगोत्रोद्भवस्य जन्नारानामदेवस्य मधुरानामदेवत्याः प्रतीशनामदेवस्याः सह कुटुम्बानां वामनासरिद्राभिषेकेश पद्मनाभा दामोदराय नमः संघर्षणावासुदेव प्रद्युम्नानोक्त पुरुषोत्तमादोक्षानारदमहात्सराजनार्दन उपेन्द्रारे श्रीकृष्णेन ब्रह्म कर्मसमारभे प्राणायामे विनियोगः ముక్కు పట్టుకొని ప్రాణాయామం చేసుకోండి. ప్రాణాయామే వినియోగ ఓం భూః ఓం భువః సుధాకర్ గారు ముక్కు పట్టుకొని ప్రాణాయామం చేసుకోండి. ఓం భూః ఓం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం తత్సవితుర్వరేణ్యం దేవస్వధీమహి యో నః ప్రచోదయాత్ ఓం భోజ్యోతిరసోమృతం బ్రహ్మ భూర్భువః శివరోం మమ అనుకోండి. నమస్కారం చేసుకోండి. నమో వాత్యాయ రేష్మ్యాయ నమో వాస్తవ్యాయ వాస్తోపాయ చ హర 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 నమః సోమాయ చ రుద్రాయ చ నమస్తామ్రాయ చ అరుణాయ చ నమః శంగాయ చ పశుపతగే చ నమః ఉగ్రాయ చ భీమాయ చ నమోగ్రే వధాయ చ दूरे नमः संहनो तमयो भवो नमः शंकराय तमयस्कराय नमः शिवाय भगवतराय नमस्तेत्याय च कौल्याय च नमः भार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ठ्याय च फेन्यं ब्रह्मसारणे पुष्पाण्डे स्कन्धमादेते षष्ठङ्गाचार्यणे दिशानं कालरात्रे महागौरे तिजाष्टमम् सिद्धिदात्रे सर्व दुर्गा प्रकीर्तिताः एतानि नामानि ब्रह्मणेव महात्मना अव्यनावस्य मानसो सूत्रमध्ये गताय नमः ओम आर्याय नमः ओम चण्डिकाय नमः ओम भवाय नमः ओम चन्द्रचूडाय नमः ओम चन्द्रमुख्ये नमः ओम चन्द्रमण्डलवासिन्ये नमः ओम चन्द्रहासकराय नमः ओम चन्द्रहासिन्ये नमः ओम चन्द्रकोटिभाय नमः ओम चिद्रूपाय नमः ओम चित्कलाय नमः ओम नित्याय नमः ओम निर्मलाय नमः ओम निष्कलाय नमः नमः शेषाय दशेभ्याय नमः ओम्याय दावस्वल्याय नमः स्वातस्याय भद्रेभ्याय च ज्येष्ठाय च कनिष्ठमावन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय दासरभाय च नमः शूराय दावभिन्दते च नमो वर्मिणे च वरोधिने च नमो विल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च दुःखाय च हनन्याय च नमो धृष्णवे च प्रमृति माता की पितापरा देवतको जनिता तनूना पराजितगो सहमानमुग्रवग्निगो हुनेवतरातो दुर्गान विश्वाक्षामत्तेव अदितुलिताग्निः रत्नवशिखमेद्योद्वरेषु सदाश्च होदानव्यसरत्से काञ्चाग्देव नवं विप्रयस्वास्मभ्यङ्गसो भगमाय नस्वा विर्विष्टवयजो निषिज्ञकुमारि धीमहि पद्मप्रिये पद्मनि पद्महस्ते पद्मामये पद्मकलायताक्ष्ये विश्वप्रिये विश्वमनोरगौले पद्मपादपद्ममयि सन्निधस्ता ऐसा पद्मासहस्ता विपुलगतपति पद्मपत्रायताक्ष्ये लक्ष्मीर्दिव्ये गजेन्द्रैर्मणिगणगजतैः मृणयो वसन्ते वसन्ते मृणयो मृणयो वसन्ते वसन्ते देवाधिवास कवय कवयताधिवासः पार्थिवासैर्वास जय भवानी जय भवानी सप्तदीपाधामतेन नारायणेति योधावन्नश्चन्ति गायेव मार्कमेव संसारसागर शिवलोद्भवा इदं स्तोत्रं पठित्वा महास्तोत्रं पठेतः सतुरत्नसंख्यावरमात्मादिपरां तस्या ब्रह्मार्षे महाकाली देवता गायत्री चन्द्रानन्दः खेरकन्दगाभिनवग्निस्तदुर्वेद स्वरूपं श्री महाकाली प्रीत्यर्थ प्रथम चरित्र पारायणे विनियोगः